वीर त्वमादितरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवैस्तुतस्तव मुच्य निवारिताभिः जानाति को न भुवि सङ्कटमोचनं त्वाम् भ्रातुर्भयादवसदद्रिवरेकबीश शापान्मुनेरधुवरं प्रतिवीक्षमाणः आनीयतं त्वमकर प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वाम् विज्ञानपयज्ञन कजास्तिमिशवर्यं सीताविमार्गणपरस्य कबेर्गणस्य प्राणान् रक्षितसमुद्रतटस्थितस्व जानाति को न भुवि सङ्कटमोचनं त्वाम् शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वारिपूनरिपुरं हुतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वाम् श्रीलक्ष्मणं निहतवान् युधिमेघनादो द्रोणाचलं त्वमुदपाडय चौषधार्थम् आनीयतं विहितवानसु मन्दमाशु जानाति को न भुवि सङ्कटमोचनं त्वाम् युद्धे दशास्य विहिते किल नागपाशै अर्ब्धां विलोक्य पृतनां मुमुहे करारि आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम् भ्रात्रान्निदं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातु मनसं त्वहि रावणं त्वाम् सैन्यानिदं निहतवान् नीलात्मजं जानाति को न भुवि सङ्कटमोचनं त्वाम् वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयगानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वम् जानाति को न भुवि सङ्कटमोचनं त्वाम्।